ओम श्री परमात्मने नमः। अथो सप्तमोऽध्यायः ज्ञानविज्ञानयोग। श्रीभगवानुवाच मय्यशक्ता मना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं यथाकाशोऽसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यमशेषतः यद्गत्वा नेभूयन्नत् ज्ञातव्यं वशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यतो तामपि सिद्ध्यानं कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारो इमे भिन्नप्रकृतिरष्टधा। अपरेयमितस्तन्यं प्रकृतिं विद्धि मे परां। जीवभूतं महाबाहो यैदं ह्रियते जगत्। एतद् यानीनि भूतानि सर्वाणि पुत्तुपधारय। अहं कृष्णस्य जगतः प्रभुः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसम् अहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणव सर्ववेदेषु शब्दखे पौरुषं पुण्यगन्धपृथिव्यां च तेजश्चास्मि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतं चाहं कामरागो विवर्जितम्। धर्मविरुद्धभूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसस्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिविर्गुणमये भावे रेवि सर्वम् इदं जगत्। मोहितं नाभिजानाति ममेभ्यः परमव्ययम्। द्वैविरेषा गुणमयी मम माया दुरतया। मामेव ये प्रपद्यन्ते मायामेतं तरन्ति ते। न मां दुष्कृतिनः मूढा प्रवर्तन्ते नराधमः। मायया प्रहितो ज्ञान आसुरं भावमाश्रितः। चतुर्विधा भजन्ते मां यनाशो कीर्तिनोऽर्जुन। आर्तजिज्ञासुरथार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानियथार्थ अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी तत्मैव मे मतम्। आस्तितो स हि युक्तात्मा ममेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेव सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैश्चरितज्ञान प्रपद्यन्ते अन्यदेवतः। त्वं तं नियम्य आस्थाय प्रकृता नियताक्षया। यो यो यं यं तनुं भक्ता
श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धा तामेव विदधाम्यहम् तया श्रद्धया युक्तस्तस्य राधानमीहते लभते च ततो कामन् मयैव विहितं हितम् अन्तवत्तु फलं तेषां तद्भतल्पमेधुषाम् देवं देवो ययो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्यं मनन्ते मां बुद्धयः परं भावमजानन्तो ममाप्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगो माया समावृतः मूढोऽयं नाभिजानाति लोको मामोजमव्ययम् वेदाहं समिति तानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन ईच्छदेशसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गयन्ति परन्तप येषां तन्तगतं पापं यणानं पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रतः जरामरणमोक्षाय ममाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मम साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मम ते विदुर्युक्तचेतसः ॐ श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय।